भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते सम्प्राप्ते सन्निहिते काले नहि नहि रक्षते डुक्रुण् करणी मूढजहि धनागमतृष्णां कुरु सद्बुद्धिं मनसि वितृष्णां यल्लभसे निजकर्मोपातं वित्तं तेन विनोदय चित्तं नारीस्तनभरनाभिदेशं दृष्ट्वा मागामोहावेशम् मां विकारं। मनसि विचिन्तया वारं वारं नलिनीदलगतजलमतितरं तद्वज्जीवितामतिशयचपलं विद्धिव्याध्यभिमानग्रस्तम् लोकं शोकाहतं च समस्तं यावद्वित्तोपार्चनसक्तः तावन्निजपरिवारो रक्तः पश्चात् जीवति चर्चन देहे वार्तां कोऽपि न पृच्छति गेः यावत् पवनो निवसति देहे तावत् पृच्छते दे कुशलं गेहे गतवति वायौ देहापाये भार्या बिभ्यते दे तस्मिन् काये अर्धमनार्थं भावय नित्यं नास्ति तत सुकलेशसत्यं पुत्रादपि धनभाचां भीतिः सर्वत्रैषा विहिता रीतिः बालस्तावत् क्रीडासक्तः तरुणस्तावत् तरुणीसक्तः वृद्धस्तावत् चिन्तासक्तः परमे ब्रह्मणि कोऽपि न सक्तः का ते कान्ता कस्ते पुत्रः संसारोऽयमतीव विचित्रः कस्य त्वं कः कुतायातः तत् त्वं चिन्तया तदिहाभ्रातः सत्सङ्गत्वे निस्सङ्गत्वं निस्सङ्गत्वे निर्मोहत्वं निर्मोहत्वे निश्चलतत्वं निश्चलतत्वे जीवन्मुक्तिः वयसि गते क कामविकारः शुष्के नीरेकारः क्षीणे वित्ते कः परिवारः ज्ञाते तत्त्वेक संसारः मा कुरुदनजनयवनगर्वम् हारतिनिषात्कालसर्पं मायामयमिदमखिलं हित्वा ब्रह्मपदं त्वं प्रविश विदित्वा प्रातः शिशिरवसन्तौ पुनरायातः काल क्रीडति गच्छत्यायुः तदपि न मुञ्चत्याशा वायुः काते कान्ता धनगतचिन्ता वातुल तव नास्ति नियन्ता त्रिजगति सज्जनसङ्गतिरेका भवति भवार्णवतरणे नौका जटिलो मुण्डीलुञ्चितकेशः काषायाम्बरं बहु कृतवेशः पश्यन्नपि न च पश्यति मूढः युदरनिमित्तं बहु अङ्गं गलितं परितं मुण्डं दशनविहीनं जातं तुण्डं वृद्धो याति गृहीत्वा दण्डं तदपि न मुञ्चत्याशापिण्डम् अग्रे वह्निः पृष्ठे भानुः रात्रौ चुबुकसमर्पित जानुः करतलभिक्षस्तरुतलवासः तदपि न मुञ्चत्याशापाशः कुरुते गङ्गासागरगमनं व्रतपरिपालनमथवादानम् ज्ञानविहीनः सर्वमतेन मुक्तिं न भजति जन्मशतेन सुरमन्दिरतरुमूलनिवासः शय्याभूतलमजिनं वासः सर्वपरिग्रहभोगत्यागः कस्य सुखं न करोति विरागः योगरतो वा भोगरतो वा सङ्गरतो वा सङ्गविहीनः यस्य ब्रह्मणि रमते चित्तं नन्दति नन्दति नन्दत्येवा भगवद्गीता किञ्चिदधीता गङ्गाजलवकणिका पीता सकृदपि पी येन मुरारिसमर्चा तस्य करोति ययोऽपि न चर्चा पुनरपि जननं पुनरपि मरणम् पुनरपि जननी झटरे शयनम् इह संसारे बहु दुस्तारे कृपया पारे पाहि मुरारे रत्या तः पुण्या पुण्यविवर्जितपन्तः योगे योगनियोजितचित्तः रमते बालोन्मत्तव देवः कस्त्वं कोऽहं कुतायातः कामे जननी को मे तातः इति परिभावितनिजसंसारः सर्वं त्यक्त्वा स्वप्नविचारः त्वयि मयि चान्यात्रैको विष्णुः व्यर्थं कुप्यसि मय्यस विष्णुः भव सर्वत्र त्वं वाञ्चस्य चिराद्यपि विष्णुत्वं शत् पुत्रौ मित्रौ पुत्रौ बन्धौ मा कुरु यत्नं विग्रहसन्तौ भव समचित्तः सर्वत्र त्वं वाञ्चस्य चिराद्यदिविष्णुत्वं कामं क्रोधं लोभं मोह त्यक्त्वात्मानं पश्यति सोऽहम् आत्मज्ञानविहीना मूढाः ते पच्यन्ते नरकनिगूढाः ज्ञेयं गीता नामसहस्रं ध्येयं श्रीपतिरूपमजस्रम् नेयं सज्जनसङ्गे चित्तं देयं दीनजनाय च वित्तं सुकतः क्रियते रामभोगः पश्चादन्तशरीरे रोगः यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणम् प्राणायामं प्रत्याहारम् नित्या नित्यविवेकविचारम् जाप्य समेतसमातिविधानं कुर्ववधानं महदवधानम् गुरुचरणाम्बुजनिर्बरभक्तः संसारादचिराद्भवमुक्तः स्तेन्द्रियमानसनियमादेवं द्रक्षसि निजहृदयस्तं देवम्